श्री गोपाल सहस्त्रनाम स्तोत्रम्। अथ ध्यानम्। कस्तूरी तिलकम ललाट पटले वक्ष स्थले कौस्तुभन। नासाग्रे वर्मौक्तिकम करतले वेणुनकरे कनकनम। सर्वार्गे हरिचंदन सुललित कंठे च मुक्तावली। रगोपश्री परिवेष्टितो विजेते गोपाल चूडामणि। फुल्लेन्दिवर कान्तिमिन्दुवदन बर्हावतंस प्रियम। श्रीवत्सार्कमुदार कौस्तुभधर पीताम्बर सुंदरम। गोपीना नयनोत्प्लार्चितो गोगोपसंघावृत। गोविंद कल्वेणुवादन पर दिव्याणक भूषा भजे। इति ध्यानम। ऊं क्ली देव कामदेव कामबीज शिरोमणि। श्री गोपाल को महिपाल सर्व वरदांत पर। धरनीपाल को धन्य पुंडरीक सनातन। गोपतिर्भूपति शास्ता प्रहर्ता विश्वतोमुख। आदिकर्ता महाकर्ता महाकाल प्रतापवान। जगत जीवो जगत धाता जगत भरता जगत वसु। मत्स्यो भीम कुहु भरता हर्ता वाराह मूर्तिमान। नारायणो हृषिकेशो गोविंदो गरुड़ध्वज। गोकुलेन्द्रो महाचंद्र शर्वरी प्रियकारक। कमलामुखलोलाक्ष पुंडरीक शुभावह। दुर्वासा कपिलो भौम सिंधु सागर सृगम। गोविंदो गोपतिर्गोत्र कालिंदी प्रेमपूरक। गोपस्वामी गोकुलेन्द्रो गोवर्धन वप्रद। नंदादि गोकुल त्रता दाता दारिद्र्य भंजन। सर्वमंगल दाता च सर्व काम प्रदायक। आदिकर्ता महिभर्ता सर्वसागर सिंधुस। गजगामी गजोधारी कामी काम कलानिधि। कलंकर हितश्चंद्रो बिंबास्यो बिंबसतम। मालाकार कृपाकार कोकिला स्वरभूषण। रामो नीलांबरो देवो हलि दुर्मर्दन। सहस्राक्षपुरी भेता महामारी विनाशन। शिव शिवतमो भेता बलाराति प्रपूजक। कुमारी वरदाय च वरेण्यो मीनकेतन। नरो नारायणो धीरो राधापतिरुदारधि। श्रीपति श्रीनिधि श्रीमान मापति प्रतिराजहा। वृंदपति कुलग्रामी धामी ब्रह्म स्नातन। रेवती मनोरामाश्चंचलिश्चारुलोचन। एस रामी राम श्रीय पति। शर्वर शर्वरी शर्व सर्वत्र शुभदायक। राधा राधायतो राधि राधा चित्त प्रमोदक। राधारति सुखोपेतो राधा मोहन तत्पर। राधावशी करो राधा हृदयाम भोजशुरपाद। राधालिंगन सन्मोहो राधा नर्तन कौतुक। राधा संजात संप्रीति राधा काम फलप्रद। वृंदपति कोशनिधिर्लोकशोक विनाशिक। चंद्रापतिश्चंद्रपतिश्चंद कोदंड भंजन। रामो दाशरथी रामो भरिगुवंश समुद्भव। आत्मा रामो जित क्रोधो मोहो मोहांत भंजन। वृषभानुर्भावो भाव काश्यपी करुणानिधि। कोलाहलो हली हाली हेली हलधर प्रिया। राधा मुखाब्ज मार्तंडो भास्करो विरजो विधु। विधिर्विधाता वरुणो वारुणो वारुणी प्रिय। रोहिणी हृदयानंदी वसुदेवात्मजो बलि। नीलांबरो रोहानेयो एस्मल। नागो नवाम्भो विरुदो विरहा वरदो बलि। गोपथो विजयी विद्वान शिपिविष्ट सनातन। परशुराम वचोग्राही वरग्राही श्रीगालहा। दमघोष तेष्टा च रथग्राही सुदर्शन। वीरपत्नी यशस्रता जराव्याधि विघातक। द्वारकावास तत्त्वज्ञो हुताशन वप्रद। यमुना वेगसेनहारी नीलांबरधर प्रभु विभु। शरासनो धन्वी गणेशो गणनायक। लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविंशन। वामनो वामनीभूतो बलिजिद्विक्रमत्रय। यशोदानंदन कर्ता यमलार्जुन मुक्तित। उलूकी महामानी दाम्बधा वैशमी। भक्तानुकारी भगवान केशवो चलधारक। केशिहा मधुहा मोहि वृषासुर विघातक। अघासुर विनाशी च पूतना मोक्षदायक। कुब्जा विनोदी भगवान कंस मृत्युर्महामखी। अश्वमेधो वाजप्यो गोमेधो नरमेधवान। कंदर्प कोटि लावण्यश्चंद्र कोटि सुशीतल। रवि कोटि प्रतिकाशो वायु कोटि महाबल। ब्रह्मा ब्रह्मांड कर्ता च कमला वांछितप्रद। कमली कमलाक्षष्ट कमला मुखलोलो। कमला व्रतधारी च कमला पुरंदर। एस महामाय महोत्कट तारकारी सुरत्रता मारी चक्षोपकारक। विश्वामित्र प्रियो दांतो रामो राजीवलोचन। लंकादिप कुल ध्वंसी विभीषण वरप्रद। सीतानंद करो रामो वीरो वारिद बंधन। खरदूषण संहारी साकेत पुरवासन। चंद्रावलीपति कूल केशी स्मर। माधवी मधुहा माधवी माधवी को माधवो मधु। मुंजत्वी गहमानो धेनुकार्यद्रात्मज। वंशी वत बिहारी च गोवर्धन अवनाश्रिया। तथा तालवनो देशी भांडीर वंशनखहा। त्रिनावर तख्ताकारी वृषभ सुतापति। राधा प्राणस्मो राधा वदनाब्ज मधुव्रत। गोपीरंजन दिव्यो लीलाकमल पूजित। क्रीडाकमल संदोह गोपिका प्रीतिरंजन। रंजको रंजनो रदगो रदगी रंग महिरूह। काम एस पुराण पुरुष कवि। नारदो देवलो भीमो बालो बालमुखाम्बुज। अंबुजो ब्रह्म साक्षी च योगी दत्तवरो मुनि। ऋषभ पर्वतो ग्रामो नदी पवनवल्लभ। पद्मनाभ सूरज्येष्ठो ब्रह्मा रुद्रो विभूषित। गणाना त्राणकर्ता च गणेशो ग्रहिलो ग्रही। गणाश्रयो गणाध्यक्ष क्रोटीकृत जगत्रय। यादवेंद्रो द्वारकेंद्रो मथुरा वल्लभो धुरी। ब्रह्म कुंतली कुंती सुत्रक्षी महामखी। यमुना वरदाता च कश्यपस्य वरप्रद। षडक्षुडवधोदामो गोपीरक्षण तत्पर। पांचजन्य क्रो रामी त्रिरामी वंजो जय। फाल्गुन फाल्गुनस्खो विराधावत्कारक। रुक्मिणी प्राणनाथश्च सत्यभामा प्रियंकर। कल्पवृक्षो महावृक्षो दानवृक्षो महाफल। अंकुशो भूसुरो भामो भामको ब्राह्मको हरि। सरल शाश्वत वीरो यदुवंशी शिवात्मक। प्रद्युम्न बलकर्ता च प्रहता दैत्यः प्रभु। महाधनो महावीरो वनमाला विभूषण। तुलसीदाम शोभाढ्यो जालंधर विनाशन। शूर सूर्यो मृकदज भास्करो विश्वपूजित। रविस्तमोहा वह्निश्च वाड्वो वड्वानल। दैत्यदर्पविनाशी च गरुडो गरुडाग्रज। गोपीनाथो महिनाथो वृन्दानाथो रोधक। प्रपंची पंचरूपश्च लतागुल्मश्च गोपति। गंगा च यमुनारूप गोदा वेत्रवती तथा। कावेरी नर्मदा तापी गंडकी सरयुस्तथा। राजसस्तामस सत्वी सर्वांगी सर्वलोचन। सुधम्यो मृतमयो योगिनी वल्लभ। शिव बुधो बुधिमता श्रेष्ठो विष्णु जिष्णु शचीपति। वंशी वंशधरो लोको विलोको मोहनाशन। रवरावो रवो रावो बालो बालबलाह। शिवो रुद्रो नलो नीलो लांगुली लांगुलाश्रय। पारद पावनो हसो हसारुणो जगतपति। मोहिनी मोहनो my महामायो महामखी। वृषो वृषाकपि काल कालीदमनकारक। कुब्ज भाग्य प्रदो वीरो रजकक्षयकारक। कोमलो वारुणो राज जलदो जलधारक। हारक सर्वपापघ्न परमेष्ठी पितामह। खड्गधारी कृपाकारी राधारमण सुंदर। द्वादशारण्य संभोगी शेषनाग फनाले। कामश्याम सुख श्री श्रीपति श्रीनिधि कृति। हरिर्हरो नरो नारो नरोत्तम ईशप्रिय। गोपालो चित्त हर्ता च कर्ता संसार तारक। आदिदेवो महादेवो गौरी गुरुर्नाश्रय। साधुर मधुर विधुर धाता भ्राता एस। रोलंबी च हयग्रीवो वानरारिर्वनाश्रय। वन वनी वनाध्यक्षो महाबंधो महामुनि। स्यमंतक मणि प्राज्ञो विज्ञो विघ्न विघातक। गोवर्धनो वर्धनीयो वर्धनी वर्धन प्रिय। वर्धन्यो वर्धनो वर्धि वार्धिन्य सुमुप्रिय। वर्धितो वृधको वृधो वृंदार्क जनप्रिय। गोपालर मणि भर्ता सांबु कुष्ठ विनाशन। रुक्मिणी हरण प्रेम प्रेमी चंद्रावलीपति। श्रीकर्ता विश्व भर्ता च नारायणन बलि। गणो गणपतिश्चिव दत्तात्रेयो महामुनि। व्यासो नारायणो दिव्यो भव्यो भावुकधारक। श्वर श्रेयसं शिव भद्रं भावुकं भाविकं शुभम। शुभात्मक शुभ शास्ता प्रशस्ता मेघनदः। ब्रह्मण्य देवो दीनानामुद्धार करणिक्षम। कृष्ण कमलपत्राक्ष कृष्ण कमललोचन। कृष्ण कामी सदा कृष्ण समस्त प्रियकारक। नंदो नंदी महानंदी मादी मादनिक किली। मिली हिली गिली गोली गोलो गोलालय गुली। गुगुली मार्की शाखी what पिपलिक कृति। मलिक कालहर्ता च यशोदाय शिव च। अच्युत केशवो विष्णुर्हरि सत्यो जनार्दन। हंसो नारायणो लीलो नीलो भक्तिप्रायण। जानकी वल्लभो रामो विरामो विघ्ननाशन। सहस्रांशुर महाभानुर्वीर बाहुर्महोदधि। समुद्रोब्धिर्कुपार पारावार सरितपति। गोकुलानंदकारी च प्रतिज्ञा परिपालक। सदाराम कृपारामो महारामो धनुर्धर। पर्वत पर्वताकारो गयो गेयो द्विजप्रिय। कमलाश्वत्रो रामो रामायण प्रवर्तक। द्योदिव दिवसो दिव्यो भव्यो भावे भयापह। पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान। विलासी साहसी सर्वी गर्वी गर्वित लोचन। मुरारिलोक धर्मज्ञो जीवनो जीवनांतक। यमो यमादिर्यमनो यामी याम विधायक। वसूली पांसुली पांसु पांडुर अर्जुन वल्लभ। ललिता चंद्रिका माली माली मालाम्बुजाश्रय। अंबुजाक्षो महायज्ञो दक्षश्चिंतामणि प्रभु। मनिर्दिन मनिश्चव केदारो बदरी श्रेय। बदरीवन संप्रीतो व्यास सत्यवती सुत। अम्रारिणी हंता च सुधा सिंधुर वेधुदे। चंद्रद रवि शिव शूली चक्री चैव गदाधर। श्रीकर्ता श्रीपति श्री श्रीदेवो देव की सुत। श्रीपति पुंडरीकाक्ष पद्मनाभो जगतपति। एस केशवो गरुड़ध्वज। नारायण पर धाम देवदेवो महेश्वर। चक्रपाणि कलापूर्णो वेदवेद्यो दयानिधि। भगवान सर्वभूतेषु गोपाल सर्वपालक। अनंतो एस निर्विकल्पो निरंजन। निराधारो निराकारो निराभासो निराश्रय। पुरुष प्रणवातीतो मुकुंद परमेश्वर। क्षणावनी सर्वभौमो वैकुंठो भक्तवत्सल। विष्णु दामोदर कृष्णो माधवो मथुरापति। देवकी गर्भ संभूतेषु दावत्सलो हरि। शिव संकर्षण शंभुर्भूतनाथो दिवसपति। अव्यय सर्वधर्मज्ञो निर्मलो निरुपद्रव। निर्वाणायको नित्यो नीलजीमूत सन्निभ। कालाक्षयश्च सर्वज्ञ कमलारूपतत्पर। ऋषिकेश पीतवासा वासुदेव प्रियात्मज। नंद गोपकुमारार्यो नवनीताशन प्रभु। पुराण पुरुष श्रेष्ठ षडक पाणि सुविक्रम। अनिरुद्ध शुक्रर्थ षोडगपानिश्चतुर्भुज। गदाधर सुरार्तिघ्नो गोविंदो नंदकायोध। वृंदावनचर सौरिर्वेणुवाद्य विशारद। त्रिनावर्तांतको भीमसाहसो बाहु विक्रम। सकटासुर संहारी बकासुर विनाशन। धेनुकासुर सरघात पूतनारेन्द्र केसरी। पितामह गुरु साक्षी प्रत्यगात्मा सदाशिव। अप्रमेय प्रभु प्राज्ञ प्रतर्क्य स्वप्नवर्धन। धन्यो मान्यो भावो भावो धीर शांतो जगत गुरु। अंतर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरु। क्षीराब्धिशयनो धाता लक्ष्मीवान लक्ष्मणाग्रज। धात्रीपतिर्मयात्मा चंद्रशेखर पूजित। लोक साक्षी जगचक्षु पुण्यचारित्र कीर्तन। कोटिमन्मथ सौंदर्यो जगन मोहन विग्रह। मंदस्मिततमो गोपो गोपिका परिवेष्टित। फुल्लार विन्नयंश्चानुरांध्र निषूदन। इंदिवरदल श्यामो बर्हि बर्हावतंसिक। मुरलीनिंदहलादो दिव्यमाल्यो वराश्रय। सुखपोलयुग सुब्रुयुगल सुललाटक। कंबुग्रीवो विशालाक्षो लक्ष्मीवान शुभलक्षण। पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रम। कलंकरहित शुद्धो दुष्ट शत्रु निबर्हण। किरीट कुंडलधर कटकार गदमुंडित मुद्रिका भरणोपेत कटिसूत्र विराजित मंजीरंजित पद सर्वाभरण भूषित विन्यस्तपादुग्लो दिव्य मंगल विग्रह गोपिका नैनानंद पूर्णश्चंद्र निभानन समस्त जगदानंद सुंदरो लोकनंदन यमुना तीर संचारी राधा मन मत वैभव गोपनारी प्रियो दांतो गोपी वस्त्रापहारक श्रृंगार मूर्ति श्रीधामा तारको मूल कारणम सृष्ट संरक्षणोपाय क्रूरासुर विभंजन नरकासुरहारी च मुरारेर्वैरमर्दन आदित्य प्रियो दैत्य भीकरश्चेन्दुशेखर जरासंध कुल ध्वंसी कंसाराती सुविक्रम पुण्य श्लोक कीर्तनीयो यादवेंद्रो जगन्नुत रुक्मिणीर्मण सत्यभामा जाम्बवती प्रिय मित्र विंदानाग्निजिति लक्ष्मणास्मुपासित सुधाकर कुले जातो एस सर्व सौभाग्य संपन्नो द्वारकायामुपस्थित भद्र सूर्य सुतानाथो लीला मानुष विग्रह सहस्र षोडश स्त्रीशो भोग मोक्षदायक वेदांत वेद्य संवेद्यो वैध ब्रह्मांडनय गोवर्धन नाथ सर्वजीव दयापर मूर्तिमान सर्वभूतात्मा आर्तत्राण परायण सर्वज्ञ सर्वसुद सर्वशास्त्र विशारद षड्गुण ऐश्वर्य संपन्न पूर्ण कामो धुरंधर महानुभाव कैवल्यदायको लोकनायक आदि मध्यांत रहित शुद्ध सात्विक विग्रह आसमान समस्तात्मा शरणागत वत्सल उत्पत्ति स्थिति संहार कारण सर्व कारणम गंभीर सर्वभावज्ञ सच्चिदानंद विग्रह विश्वक्सेन सत्यसंत सत्यवान सत्य विक्रम सत्यव्रत सत्य संज्ञ सर्वधर्म प्रायण आपनार्ति प्रश्मनो द्रौपदी मानरक्षक कंदर पजनिक प्राज्ञो जगन्नाथ कवैभव भक्तिवश्यो गुणाती सर्वैश्वर्य प्रदायक दम्भोष सुतद्वेषी बाण बाहु विखंडन भीष्म भक्ति प्रदो दिव्य कौरवान वयनाशन कौन्तेय प्रिय बंधुश्च पार्थस्यन्दन सारथी नारसिंहो महावीर स्तंभ जतो महाबल प्रहलाद व्रत सत्यो देव पूज्यो भयंकर उपेंद्र इंद्रवर्जो वामनो बलिबंधन गजेंद्र व्रत स्वामी सर्वदेवन मस्कृत शेष परिरक्षयनो वैंते जयी अव्याहत अबलेश्वर्य संपन्न पूर्ण मानस योगेश्वरेश्वर साक्षी क्षेत्रज्ञो ज्ञानदायक योगिरत्पूर्ण कजावासो योग मायास्मन्वित नाद बिंदु कलातीतश्चतुर्वट सुषुना मार्ग संचारी संदेह स्यांतर स्थित देहेन्द्रियमन प्राण साक्षी चेत प्रसादक सूक्ष्म सर्वगतो देहि ज्ञान दर्पण गोचर तत्वत्रयात्मको व्यक्त कुंडली समुपाश्रित ब्रह्मणीय सर्वधर्मज्ञ शांतो दांतो गतक्लम श्रीनिवास सदानंदी विश्वमूर्तिर महाप्रभु सहस्त्र शीर्षा पुरुष सहस्त्राक्ष सहस्त्रपाद समस्त भुवनाधार समस्त प्रांक्षिक समस्त सर्वभावज्ञो गोपिका प्रांक्षिक नित्योत्सवो नित्य सौख्यो नित्य श्री नित्य मंगल व्यूहार्चितो जगन्नाथ श्री वैकुंठ पुराधिप पूर्णानंद घनीभूतो गोपवेश धरो हरि कलाप कुसुम श्याम कोमल शांत विग्रह गोपाल गणावृतो नंतो वृंदावन समाश्रय वेणुवादरत श्रेष्ठो देवाना हितकारक बालक्रीडास्मासक्तो नवनीत तस्कर गोपाल कामिनी जरश चोर जर शिखामणि परं ज्योति पराकाश परावास परिस्फुट अष्टाक्षरो मंत्रो व्यापको लोक पावन सप्तकोटि महामंत्र शेखरो देव शेखर विज्ञान ज्ञान संधान तेजोराशर जगतपति भक्त लोक प्रसन्नात्मा भक्त मंदार विग्रह भक्त दारिद्र्यद मनो भक्ताना प्रीतिदायक भक्ताधिनिम्ना पूज्यो भक्त लोक शिवनकर भक्ताभीष्ट प्रद सर्व भक्ता गो घनिकृंतन अपार करुणा सिंधुर भगवान भक्त तत्पर इति श्री राधिकानाथ सहस्त्रम नाम कीर्तितम स्मरणात्मा प्राशीना खंडन मृत्युनाशनम वैष्णवाना प्रियकर महारोग निवारणम ब्रह्महत्या सुरापन परस्त्री गमन तथा परद्रव्यपहरण परद्वेष समन्वितम मानसम वाचिकम कायम यत् पापम पापसंभवम सहस्त्रनाम पठनात् सर्व नश्यति तत्क्षणात् महादारिद्र्ययुक्तो यो वैष्णवो विष्णु भक्तिमान कार्तिक्या समथिद्रात्रो शतमष्टोत्तर क्रमात् पीतांबर धरो धीमा सुगंधि पुष्पचंदने पुस्तकम पूजयित्वा तु नैवेद्याद्भिरेव च राधा ध्यान रिक्तो धीरो वनमाला विभूषित शतमष्टोत्तर देवी पठेन नाम सहस्त्रकम चैत्र शुक्ले च कृष्णे च कुहु संक्रांतिवासरे पठित्व्यं प्रयत्नेन त्रैलोक्यं मोहयेत् क्षणात् तुलसी माल्या युक्तो वैष्णवो भक्तिपर रविवारे च शुक्रे च द्वादश्या श्राद्धवासरे ब्राह्मण पूजयित्वा च भूजयित्वा विधानात् पठेन्नाम सहस्त्रं च तत् सिद्धि प्रजायते महानिशाय सततं वैष्णवो यः पठेत् सदा देशांतर्गता लक्ष्मी समायाति न संशय त्रैलोक्ये च महादेवी सुंदरी काममोहिता मुग्धा स्वयं समायान्ति वैष्णव च भजन्ति ता रोगी रोगात् प्रमुच्येत बधु मुच्येत बंधनात् गुर्विणी जनयेत् पुत्रं कन्या विन्दति सत्पतिम् राजानो वश्यता यान्ति किं पुनः क्षुद्रमानवा सहस्रनाम श्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वमाप्नोति वैष्णवो नात्र संशय वंशीतटे चान्यवटे तथा एस कादम्पात्पत्ले गोपालमूर्ति सन्निधौ यः पठेद् वैष्णवो नित्यं स याति हरिमन्दिरम् कृष्णेनोक्तं राधिकायै मया प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया त्वयि वरारोहे प्रोक्तमेतत् सुदुर्लभं गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन शठाय पापिने चैव लम्पटाय विशेषत न दातव्यं न दातव्यं न दातव्यं कदाचन। देयं शिष्याय शान्ताय विष्णुभक्तिर्ताय च। गोदानब्रह्मयज्ञादेर्वाजपेयस्य च। अश्वमेधसहस्रस्य फलपाठे भवेद् ध्रुवम्। मोहनं स्तम्भः चैव मारणोच्चाटनादिकम्। यद्यद्वाञ्छति चित्तेन तत्तत्प्राप्नोति वैष्णव। एकादश्या नर स्नात्वा सुगन्धिद्रव्यतैलकै। आहार ब्राह्मणे दत्त्वा दक्षिणा स्वर्णभूषणम्। ततः सर्व प्राप्नोति मानव। शतावृतं सहस्रं च यः पठेद् वैष्णवो जन। श्री वृन्दावनचन्द्रस्य प्रासादात् सर्वमाप्नुयात्। यद्गृहे पुस्तकं देवी पूजित चैव तिष्ठति। न मारी न च दुर्भिक्ष नोपसर्ग भयं क्वचित्। सर्पादि भूतयक्षाद्या नश्यन्ति नात्र संशय। श्री गोपालो महादेवी वसेत् तस्य गृहे सदा। गृहे यत्र सहस्रं च नाम्ना तिष्ठति पूजितम्।